सद्योः जातो वृषभः कनेन प्रभक्तुमावदन्तः सुतस्य साधोः पीप प्रतिकामम् यथा तेरसा शिरः प्रथमम् सोम्यस्य यज्जायथास्ततः रस्य कामेंसोः पीयूषमपि भोगिरिष्ठाम् ते माता परियोषा जनित्रे महः पितुर्दमासिञ्चदग्रे उपस्थाय मातरमन्नमैष्टदिग्ममपश्यदभिसो ममूधाः प्रजापयन्नतरद्गृत्सो अन्यान् महानी चक्रे पुरुधः प्रतीकः उग्रस्तु राषालभिभूत्योजायथा वसन्तन्वञ्चक्रजेषः पष्टारमिन्द्रो जनुषा विभूजामुष्या सोममपि पच्चमूषु सुनम्भूवेम मघवानमिन्द्रमस्मिन् भरे नृतमम्बाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् शंसा महामिन्द्रम् यस्मिन् विश्वा दृष्टयः सोमपाः काममव्यन् यम् सुक्रतुम् धिरणे बिभ्वदष्टम् घनम् वृत्राणाम् जनयन्त देवाः यन्ननगिः पृतनासु स्वराजम् विदातरातिमृतमम् हरिष्ठाम् यनतमः सत्त्वभिर्योः सूषैः पृथुज्रया अविनादाजुर्दस्योः सहा वृत्सुतरनिर्नार्वा व्यानसी रोदसी मेहनावान् भगोनकारे हव्यो मतीनाम् पिते वचारुः सुहवो वयोधाः धर्ता दिवो रजसस्पृष्टभूर्ध्वो रथो न वाजुर्वसुभिर्नियुत्वान् क्षपाम् हस्ता जनिता सूर्यस्य विभक्ता भागम् धिषणे ववाजम् सुनम्भूवेम मघवानमिन्द्रमस्मिन् भरे नृतमम्बाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् इन्द्रस्वाहा विपदयस्य सोम आगत्यातुम्रो वृषभो मरुत्वान् ओरुव्यजाः प्रणता मेभिरन्नैरास्य हविस्तन्वा कामवृद्ध्याः आदे सपर्यूयवसे युनज्ञयोरणः प्रतिपः सृष्टिमावाह इहत्वाधेजुर्हरजस्तु प्रपिपात्वा अस्य सुषूतस्य चारोः गोभिर्मिक्षुम् दधिरे सुपारमिन्द्रम् ज्येष्ठ्या यथाजसे गृणानाः मन्दानः सोमम् पपिवाम् वेजेषेन् समस्मभ्यम् पुरुधा गायीषण्य इमम् कामम् मन्दजागोभिरस्वैश्चन्द्रवताराधसा पप्रथश्च स्वर्गवामतिभिस्तुभ्यम् विप्रालिन्द्राय वाहः कुशिकासो अक्रन् सुरम्भूवेम मघवानमिन्द्रमस्मिन् भरे नृतमम्बाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् चर्षणीधृतम् मघवानमुख्या अमिन्द्रम् गिरो बृहतीरभ्यनूषत वावृधानम् पूर्वभूतम् सुव्यक्तिभिरमर्त्यम् जरमानम् दिवे दिवे शतक्रतुमन्नवम् शाकिनम् नरम् गिरो मयिन्द्रमुपयन्ति विश्वताः वाजसनिम् पूर्भिदम् तूर्णीमप्तुरम् धामसा च मभिषाचम् सर्विदम् आकरे वसोर्जलितापनस्य तेनेहसस्तु भयिन्द्रो दुवस्यति विपस्वरस्वदनाहि विप्रिये सत्रासाहमभिमादिहनम् स्तुहि गृणामुत्वारुतामङ्गीर्भिरुक्तैरभिप्रवीरमर्चता सबाधाः संसहदे गुरुमायोजीः ते नमो अस्य प्रतिभजेकजीशे पूर्वीरस्य निःश्रितो मर्त्येषु कुतो वसूनि पृथिवी बिभर्ति
इन्द्रायद्यावोषधीरुदापो रयिम् रक्षन्ति जीरयौवनानि तुभ्यम् ब्रह्माणि गिरजिन्द्र तुभ्यम् सत्रादधिरे हरिवो जुषस्व बोध्या आविरवसो नूतनस्य सखे वसो जरितृभ्यो वयोधाः इन्द्रमरुत्व इह वाहिरो मञ्जथाचार्याते अबीबः सुतस्य तव प्रणीतीतव सूरसर्वन्नामी वासन्ति कवयः सुयज्ञाः समावसान इह वाहिरोमम् मरुद्भिरिन्द्रसखीभिः सुतम् नाः जातम् यत्त्वा परिदेवा अभूषन्महे भराय पुरुहूत विश्वे अप्तूर्ये मरुत आपिरेषो मन्दन्निन्द्रमनुदातिवाराः तेभिः साकम् पीबतु वृत्रघातः सुतम् सोमम् दासुषस्वे सधस्ते इदम् ह्यन्वोजसा सुतम् राधानाम् पदे इवात्वा अस्य गिर्वणः यस्ते अनुस्वधामसत्सुते नियच्छतन्वम् सत्त्वा ममत्तु सोम्यम् रते अस्मोतु कुक्षोप्तेन्द्रब्रह्मणाशिराः प्रबाहुसूरराधसे ध्यानावन्तम् करम्भिणमपूपवन्तमुत्थिनम् इन्द्रः प्रातर्जुषस्वनः पुरोडासम् पचत्यम् जुषस्वेन्द्रागूरस्व च तुभ्यम् हव्यानि सिस्रते पुरोडासम् च नोघसो जोषयासे गिरश्च नः वधूयुरिवयोषणाम् पुरोडासम् सरश्रुतप्रातः सावेजूषस्वरः इन्द्रक्रतुर्हिते बृहन् माध्यम् दिनस्य सवर्णस्य धानाः पुरोडासमिन्द्रकृष्वेह चारुम् त्रयस्तोताजरितातूर्ण्यर्थो वृषायमानमुपगीर्भिरीष्टे तृतीये धानाः सवने पुरुष्टुतपुरोडासमाहूतम् मामहस्वनः भुवन्तम् वाजवन्तम् त्वागभे प्रयस्वन्तमुपशिक्षेमधीतिभिः भूषण्वते तेजकृमाकरम्भम् हरिवते हर्यस्वायधानाः अपूपमध्यसगनो मरुद्भिः सोमम् विभवृत्रः सूरविद्वान् प्रतिधाना भरततूजमस्मै पुरोडासम् वीरतमाय नृणाम् दिवे दिवे सदृशीरिन्द्रतुभ्यम् वर्धम् दुत्वा सोमपेयाय धृष्णो इन्द्रापर्वता बृहता रथेन वामीरिष आवहतम् सुवीराः ीगम् हव्यान्यध्वरेषु देवावर्धेताम् येभिर्नयावदन्ता तिष्ठा सुखम् मघवन्मापराधाः सोमस्य नत्वा सुषूतस्य यक्षि विदुर्नवित्रस्य च मारभेद इन्द्रस्वादिष्ठया गिरा स जीवः संसावाध्वर्यो प्रतिमे गृणीहीन्द्रायवाहः कृणवामजुष्टम् एदम् बर्हिर्यजमानस्य सीताथा च भूदुःखमिन्द्राय सस्तम् ध्यायेदस्तम् मघवान् सेजुयो निस्तदित्वा युक्ता हरयो वहन्तु यदा कदा च सुनवामसोममग्निष्ट्वा दूतो धन्वात्यच्छ परायाहि मघवन्ना च याहीन्द्रभ्रातरुभयत्रा ते अर्थम् यत्र रथस्य बृहतो निधानम् विमोचनम् वाजिनो रासभस्य अपास्वमस्तमिन्द्रप्रजाहि कल्याणीर्जायासुरणम् गृहेते यत्र रथस्य बृहतो निधानम् विमोचनम् वाजिनो दक्षिणावत् इमे भोजा अङ्गीरसो विरूपादिवस्पुत्रासो असुरस्य वीराः विश्वामित्राय ददतो मघानि सहस्रसावे प्रतीरन्त आयुः
रूपम् रूपम् मघवा वो भवीति वाजा कृण्वानस्तन्वा अम्बरिस्वा यद्दिवः परिमुहूर्तमाघास्वैर्मन्त्रैरनृतुपारता वा महाङ्गृहिर्देवजा देवजूतोस्तभ्नात् सिन्धुमन्नवम् प्रचक्षाः विश्वामित्रो यदवहत्सुधा समप्रियायत कुशिकेभिरिन्द्राः हंसाजीव कृणुतः श्लोकमद्रिभिर्मतम् तो गीर्भिरध्वरे सुते स च देवेभिर्विप्राऋषयो नृचक्षसो विपीबध्वम् कुशिकाः सौम्यम् मधु उपप्रेत कुशिकाश्चेदयध्वमस्वम् राजे प्रमुञ्चता सुतासाः राजा वृत्तम् जङ्घनः प्रागभागुतगता यजाते वरा पृथिव्याः यजिमे रोदसी मुखे अहमिन्द्रमदुष्टवम् विश्वामित्रादरक्षते ब्रह्मेदम् भारतञ्जनम् विश्वामित्रा अरासत ब्रह्मेन्द्राय वज्रिणे करदिन्दः सुराधसः किन्ते कृण्वन्ति कीकाटेषु गाभोदाशिरम् दुःख्रेण तभन्ति घर्मम् आनो भरप्रमागन्धस्य वेदो नैता साकम् माघवन् रन्धयानः सर्परीरमातिम् बाधमाना बृहन्मीमाय जमदग्निदत्ता आसूर्यस्य दुहिता तदानश्रवो देवेष्वमृतमजुर्यम् सर्परीरभरत्तूजमेभ्योऽधिस्रवः पाञ्चजन्यासु कृष्टिषु सा भक्ष्या आनम् जमाजुर्दधानायाम् मे परस्तिरमदग्नयो ददुः स्थिरौ गावो भवताम् वेरुरक्षो मेढा विबर्हिमायुगम् विसारि इन्द्रः पादल्ये ददताम् सवीतोररिष्टने मे अभिनस्तचस्व बलम् देहि तनूषु नो बलमिन्द्रानलुत्सूनः बलम् तोकायतनयाय जीवसे त्वम् हि बलता असि अभिव्ययस्व खदिलश्च सारमोजो देहि स्पन्दने शिंसपायाम् अक्षवीलो वीलितवीलयस्व मायामादस्मादवजीहि पोनः अजमस्मान्वनस्पतिर्माचः माचरीरिषत् स्वस्या गृहेभ्यः वसा विमोचनात् इन्द्रोदिभिर्बहुलाभिर्ना अद्ययाच्छेष्टाभिर्मघवञ्छूरजिन्व यो नोद्वेष्टिधरस्तस्पदेष्टयमुद्युष्मस्तमुप्राणो जहातु परसुम् सिद्वितपतिसिम्बलम् सिद्विगृह्यति मुखादीदिन्द्रजेषन्ति प्रयस्ताभेन वस्यति न सायकस्य जिगिते जनासो लोधम् नयन्ति पशुमन्यमानाः नावाजिनम् वाजिनाः हासयन्ति न गर्दभम् पुरो अश्वान्नयन्ति इमयिन्द्रभरतस्य पुत्राभिभित्वम् चिकितुर्न प्रभित्वम् हिन्वन्त्यश्वमलनन्न नित्यम् द्यावाजम् परिणयन्त्याजौ इमम् महे विदध्याय शोषम् सस्वत्रत्वयीड्याय प्रजभ्रुः शृणोतु नोदम् येभिरणीकैः शृणोत्वग्निर्दिव्यैरजस्रः मही महे दिवे अर्चा पृथिव्यै कामो मयिच्छम् चरति प्रजानन् ययोर्हस्तो मे विदधेषु देवाः स पर्यवो मादयन्ते स चायोः युवोर्ऋतम् रोदसी सत्यमस्तु महेषु नस्तु विदाय प्रभूतम् इदम् दिवे नमो अग्ने पृथिव्यै स पर्यामि प्रजसाजाभिरत्रम् उतो इमाम् पूर्व्याः विभिद्रऋता वरीरोदसी सत्यवाचाः नरश्चिद्वाम् समिधे सूरसातौ मन्दिरे पृथिविवे विधानाः को अद्धावेदक इह प्रवोचद्देवान् अच्छापथ्या
समेति दृश्येषामपमासदांसि परेषु जागुह्येषु व्रतेषु कविर्नृचक्षा अभिषेमचष्टऋतस्य यो नाविघृते वदन्ति नानाचक्रादे सदनम् यथा वेस्समानेन क्रतूना संविधाने समान्याभियूते दूरे अङ्गे ध्रुवे पते तस्थतर्जागरूके उत स्वसारायुवती भवन्ति आरुब्रुवादे मिथुनानि नाम विश्वे देते जनीमासं विविक्तो महो देवान् बिभ्रदीनं व्यथेते एतद्ध्रुवं पत्यते विश्वमेकं चरत्पदत्रिविषूणं विजातम् सना पुराणमध्ये न्यारान् महःपितुर्जनितुर्जामितन्नाः देवासो यत्र वनितारगेवैरुगौ पथिव्यूते कस्तुरन्तः इमम् स्तोमम् रोदसी प्रब्रवीम् युदूदराः शृण्वन्नग्निजिह्वाः नेत्रः सम्राजो वरुणो युवानादित्यासः कवयः पप्रधानाः हिरण्यवाणिः सवितासु जिह्वस्त्रिरादिवो विदथे पत्यमानः देवेषु च सवितश्लोकमश्रेरादस्मभ्यमासूपसर्वतातिम् सुहृत्सु पाणिस्ववाङ्कृता वा देवस्तष्टावसेतानि नोधात् ऊषण्वन्तर्भवो मादयध्वमूर्ध्वग्रावाणो अध्वरमातष्ट विद्युद्रथा मरुतरिष्टिमन्तो दिवो मर्या ऋतजातायासाः सरस्वती शृण्वन् यज्ञिया सोधातारयम् सह वीरम् दुरासः विष्णुम् स्तोमासः पुरुदस्ममर्कभगस्येव कारिणो यामानिग्मन् पुरुक्रमः कगुहो यस्य पूर्वीर्नमर्धन्ति युवतयो जनित्रीः इन्द्रो विश्वैर्वीर्यैः पत्यमानबुभे आपप्रौरोदसी महित्वा पुरन्दरो वृत्राधिष्णुषेण सङ्गृभ्यानाभरा भूरि वस्वः न सत्या मे पितरा बन्धुपृच्छा सजात्यमस्विनोश्चारुनाम इवम् निस्थौरयुगौ नो रजीनाम् रात्रम् रक्षेथे अकवैरदब्धा महत्तद्वः कवयश्चारुणामयद्धदेवा भवथ विश्व इन्द्रे सखर्भिः पुरुहूतप्रियेभिरिमाम् धियम् सातये दक्षतानः अर्यमाणो अदितिर्यज्ञियासो दग्धानि वरुणस्य व्रतानि योतनो अनहत्यानि गन्तो प्रजावान्नः पशुमास्तु गातुः देवानाम् दूतः पूरुधः प्रसूतो नागान्नो वोचतु सर्वता शृणोतु नः पृथिवीद्यो ऋतापः सूर्यो नक्षत्रेरुर्वा अन्तरिक्षम् शृण्वन्तु नो वृषणः पर्वतासो ध्रुवक्षेमासैलजापदन्तः आदित्यैर्नो अदितिः शृणोतु यच्छन्तु नो मरुतः सर्म भद्रम् सदा सुखः पीतुमाम् पन्था मध्वा देवावोषधीः सम्पिवृक्त भगवो मे अग्ने सख्येन वृद्ध्या उद्राजो अस्याम् सदनम् पुरुक्षोः स्वदस्वहव्यादिदेह्यस्मद्या अत्सम्मीमिः स्रवांसि विश्वाङ्गग्ने वृत्सुताम् जेषि शत्रूनः विश्वासुमनादीदिहीनः पुरः पूर्वा अधयद्यूषर्महद्विजज्ञे अक्षरम् पदे गोः देवानामनुप्रभूषणम् महद्देवानामसुरत्वमेकम् मोषो नो अत्र जुहुरन्त देवा मा पूर्वे अग्ने पितरः पदज्ञाः पुराण्योः सद्मनोः केतुरन्तर्महद्देवानामसुरत्वमेकम्
इमे पुरुत्रापादयन्ति कामाः संयच्छादीद्ये पूर्व्याणि समिद्धे अग्रवृतमिद्वदेव महद्देवानामसुरत्वमेकम् समानो राजा बिभृतः पुरुत्रासये सया सुप्रयूतो वनानु अन्यावत्सम्भर दिक्षेति माता महद्देवानामसुरत्वमेकम् आक्षित्पूर्वास्वपरा अनूरुः सद्यो जाता सुतरुणीष्वन्तः अन्तर्वतीः सुपते अप्रवीता महद्देवानामसुरत्वमेकम् स योः परस्तादधनद्विमाता बन्धनश्च रतिवत्सजेकाः नेत्रस्य वरुणस्य व्रतानि महद्देवानामसुरत्वमेकम् माता होता विदथेषु सम्राडङ्ग्रञ्चर दिक्षेति बुध्रः प्ररण्याः निरण्यवाचो भरन्ते महद्देवानामसुरत्वमेकम् सूरस्येव युध्यतो अन्तमस्य प्रतीचीरम् ददृशे विश्वमायत् अन्तर्मतिश्च रतिनिष्ठिधङ्गोर्महद्देवानामसुरत्वमेकम् निरेवेदि फलितो दूतः स्वन्तर्महांश्च रतिरोचनेन बभूंषि बिभ्रदभिनो विचष्टे महद्देवानामसुरत्वमेकम् विष्णुर्गोपाः परमम् पादिपादः प्रियाधामान्यमृता दधानः अग्निष्टा विश्वाभुवनानि वेद महद्देवानामसुरत्वमेकम् नानाचक्रादे यम्या आपपूंसितयोरण्यद्रोचते कृष्णमन्यत् स्यावी जयतरुषी तस्वसारौ महद्देवानामसुरत्वमेकम् माता जयत्र दुहिता च धेनूसभद्दुघे धापयेते समीची ऋतस्य ते सदशीले अन्तर्महद्देवानामसुरत्वमेकम् अन्यस्याः वत्सम् व्रीहतीमीमा जगयाः भुवानि दधे धेनुरूधाः ऋतस्य सापयसा पिन्वतेनाः महद्देवानामसुरत्वमेकम् अपद्यावस्ते पुरुरूपावपुंस्योद्वातस्थोऽत्यभिम्रेरीहाना ऋतस्य रत्नविचरामि विद्वान् महद्देवानामसुरत्वमेकम् पदेयैव निहीते तस्मे अन्तस्तयोरन्यद्गुह्यमाविरन्यत् सद्धीजीनावत्स्या आसा विषूची महद्देवानामसुरत्वमेकम् आधेनवोऽधुनयन्तामसि स्वे स्वभर्दुघाः स्वसजा अप्रादुग्धाः नव्यायुपतयो भवन्तीर्महद्देवानामसुरत्वमेकम् यदन्यासो वृषभोरोरवीधिसो अन्यस्मिन् यूथे निदधातिरेताः स हि क्षपावान् स भगस्य राजा महद्देवानामसुरत्वमेकम् वीरस्य नु स्वस्यम् जनासः प्रणुवोचाम विदुरस्य देवाः षोडायुक्ताः पञ्चावहन्ति महद्देवानामसुरत्वमेकम् देवस्तष्टाः सविता विश्वरूपः पुपोषः प्रजाः पूर्धा जान इमाद विश्वाभुवनान्यस्य महद्देवानामसुरत्वमेकम् महीसमीरस्तम्वासमीची उभेदे अस्य वसूनान् दृष्टे शृण्वे वीरो विन्दमानो वसूनि महद्देवानामसुरत्वमेकम् इमाम् च न पृथिवीम् विश्वधाया उपक्षेति हितमित्रो न राजा पुरःसदश्चर्मसदो न वीरा महद्देवानामसुरत्वमेकम् निःशिद्धरीस्तमोषधीरुतापो रयन्त इन्द्रपृथिवी बिभर्ति
सखायस्ते वामभाजस्यामहद्देवानामसुरत्वमेकम् भद्रम् नो अपि वातयमनाः हरिः मीनन्दिमालिनो न धीरा व्रता देवानाम् प्रथमा ध्रुवाणि न रोदसी अध्रुवा भेद्याभिर्न पर्वताभिनमेतस्थिवांसाः षड्भाराण्येको अचरम् विभद्रुतम् वरिष्ठमुपगावागुः तिस्रो महीरुपरास्वस्तुरत्यागुहाद्वे निहिते दर्शेकाः नृपाजस्य वृषभो विश्वरूपभूत त्रिधा पूरुधः प्रजावान् त्रयणीकः पच्यते माहीनावांसरेतोधा वृषभः स्वस्वदीनाम् अभीगासाम् पदवीरबोध्यादित्यानामक्वेदारुनाम आपश्चिदस्मा अरमन्तदेवीः पृथग्वजन्तीः परीडेव वृञ्जन् त्रिषधस्था सिन्धवस्त्रिष्टवीणामुतत्रिमाता विदधेषु सम्राट् ऋतावरीर्योषणास्ति स्वाभ्यास्त्रिरादिवो विदधे पत्यमानाः त्रिरादिवस्य वितर्वार्याणि दिवे दिवासु भद्रन्नो अह्नाः त्रिधातु राज आसु भावसु निभगत्रादर्धिगणे सातयेधाः त्रिरादिवस्य वितासोषवीतिराजाः नामित्रावरुणासु पाणी आपस्थितस्य रोदसे चतुर्वीरत्रम् भिक्षन्दसवितुः समाज ऋतमादूनसारोचनानि त्वयोः राजन्त्यसूरस्य वीराः ऋतावानगिषिरादूलभाः शस्त्रिरादिवो विदथे सन्तु देवाः प्रमे विभिक्वाविदन्मनीषाम् धेनुम् चरम् तीम् प्रयूतामगोपाम् सद्यश्चिद्यादुजुहे भूरि धासेरिन्द्रस्तदग्निः पाणिकारो अस्याः इन्द्रस्तु कूटामृषणासु हस्ता दिवो न प्रीताः स्वयम् दूदुह्रे विश्वे यदस्याम् रणयम् तदेवाः प्रवोत्र वसवः सुम्नमस्याम् याजामयो वृष्ण इच्छन्ति सत्यम् न मस्यन्ति यर्जानते गर्भमस्मिन् अच्छा पुत्रम् धेनवो वावसानामनश्चरन्ति बिभ्रतम् वपूंषि अच्छा विरोदसि सुमेघे ग्राम्णो युजानो अध्वरे मनीषाम् इमावूते मनवे भूरि वारा ऊर्ध्वा भवन्ति दर्शता गजत्राः याते जिह्वा मधुमती सुमेधा अग्ने देवेषूच्यत बुरुचि तयेह विश्वाम् अवसे यजत्राणासादय पायया चा मधूनि याते अग्ने पर्वतस्य वधारासश्चन्ति पीपयद्देव चित्रा तामस्मभ्यम् प्रमदिम् जातवेदो वसोरास्वसुपतिम् विश्वजन्याम् धेनुः प्रत्नस्य काम्यम् दुहानान्तः पुत्रश्च रति दक्षिणायाः आद्योदयम् वहति शुभ्रया मोषधस्तोमो अश्विनावजीगः सुयुग्वहन्ति प्रतिभामृतेनोर्ध्वा भवन्ति पितरेः वमेधाः जनेधामस्मद्विपनेर्वनीषाम् युवोरवश्च कृमाजातमर्वाणि सुयुग्भिरस्मै सुहृदारथे रजस्राभिमाम् श्लोकमग्रेः किमङ्गपाम् प्रत्यवर्तिम् गमिष्ठाहुर्विप्रासो अश्विना पुराजाः आमन्येदामगदम् कश्चिदे वैर्विश्वे जनासो अश्विना हवन्ते
इमाहि वाम् गोरुजीकामधूनि प्रमित्रासो न ददुरुस्रो अग्रे चिरः पुरोचिदस्विनारजाम् स्याम् घोषो वाम् मघवानाजनेषु ये हया दम्पतिभिर्देवजानेर्दस्राभिमेवाम् निधयो मधूनाम् पुराणोकः सख्यम् शिवम् वाम् युवोर्न रात्रवीणम् जह्नाव्याम् पुनः कृण्वानाः सख्या शिवानि मध्वा मदेम सहनूषमानाः अश्विना वायुना युवम् सुदक्षा नियुद्भिश्च सजोषसा युवाना नासत्यातिरो अह्नम् जुषाना सोमम् विपदमसृधा सुदानु अश्विना परिभामिषः पुरोचिरेजर्गेर्भिर्यतमाना अमृद्ध्राः अथो गवामृतजा अद्रिजूतः परिद्यावा पृथिवीयादि सद्यः अश्विनामधुरुत्तमो युवाकुः सोमस्तम् पातमागतम् दुरोणे रथो गवाम् भूरिवर्पः कलिकृत्सुतावतो निष्कृतमागमिष्टः मित्रो जनान्यादयति ब्रुवाणो मित्रोदाधार पृथिवीमुदद्याम् मित्रः कृष्टेरनिमिषाभिचष्टे मित्राय हव्यम् घृतवज्जुहोत प्रथमित्रमर्तो अस्तु प्रयस्वान्यस्त आदित्यशिक्षतिम् व्रतेन न हन्यते न जीयते त्वोतो नैनमम् भो अश्नात्यन्ते तो न दूरात् अनमीवासकिलजामदन्तो मितज्ञ भो वरिवह्ना पृथिव्याः आदित्यस्य व्रतमुपक्षियन्तो वयम् मित्रस्य सुमतौ स्याम अयम् मित्रो नामस्य सुसेवो राजा सुक्षत्रो जनिष्ठभेदाः तस्य वयम् सुमतो यज्ञयस्यापि भद्रेदो मनसे स्याम महादित्यो नमसोपसद्यो जातयज्ञनो गृणते सुसेवाः तस्माजेतत्पन्यतमाय दृष्टमग्नो मित्राय हविराजुहोत मित्रस्य दर्शनीहृतो वो देवस्य सानसि जुम्नम् चित्रस्रवस्तमम् अभियो वाहिनादिवम् मित्र बभूव सप्रथाः अभिस्वरोभिः पृथिवीम् मित्राय पञ्चाये विवेदना अभिष्टे सवसे स देवान् विश्वान् बिभर्ति मित्रो देवेष्वायुषु जनाय वृक्तपरिहिषे इष्टव्रता अकः इहेह भो मनसा बन्धुता नरवसुजो जग्मुरभिषा निवेदसा याभिर्मायाभिः प्रतिज्योतिवर्पतः सौधन्वना यज्ञियम् भागमानसा याभिः सचेभिस्तमसा अपिंसतजया धिया कामरिणीतचर्मणः ये नगरी मनसा निरदक्षततेन देवत्वमृभवः समानसा इन्द्रश्च सख्यमृभवः समानसन्मनोर्नपातो अपसो दधन्विरे सौधन्वनासो अमृतत्वमेरीरे विष्टे समीभिः सुकृतः सुकृत्यया इन्द्रेण जात सरथम् सुते सचाम् अथो वसानाम् भवता सहस्रिया नवः पृथिवैषु कृतानि वाघतः सौधन्वनानुभवो वीर्याणि च इन्द्रारुभिर्वाजवद्भिः समुक्षितम् सुतम् स ममावृढस्यागभस्योः धियेषिकामगमन्धाजुषो गृहे सौधन्वनेभिः स्वगमत्स्वानृभिः इन्द्रर्भुमान् वाजवान् मत्स्वेहनोऽस्मिन् सवने सच्चा पुरुष्टुत इमानि तुभ्याम् स्वराणि जेमिरेर्भरा देवानाम् मनुषश्च धर्मभिः इन्द्रर्भुभिर्वाजिभिर्वाजयन् निहस्तोमम् जरितुरुपजाहि यज्ञियम्
शतम् केतेभिर्हृदेभिराजवे सहस्राणीथो अध्वरस्य होमानि उषोपाजेन वाजिनि प्रचेतास्तोमम् जुडस्व गृणतो माघोनि पुराणी देवी वधिः पुरम् धिरणव्रतम् च रसि विश्ववारे उषो देव्यमर्त्या विभाहि चन्द्ररथा सूनुता जीरयन्ति आत्वा वहन्तु सुयमासो अस्वाहिरण्यवर्णाम् पृथुपा च सोजे उषः प्रतीचे भुवनानि विश्वोर्ध्वातिष्ठस्य मृतस्य केतुः समानमर्थम् चरणीयमाना चक्रमीवनम् यस्याववृत्स्व अवस्यूमेव चिन्वति मघोऽन्युषायादिस्वसरस्य पत्नी स्वा अर्जनन्ति सुभगा सुतं सा आन्ताद्दिवः पप्रधा पृथिव्याः अच्छावो देवी मुषसम् विभातीम् प्रवो भरध्वम् नमसा सुभृत्यम् ऊर्ध्वम् मधुधादिविपाजो अस्रेत्परो धरारुचरण्वसन्दृग् कृतावरेवो अर्कैरबोध्या रेवतीरोदसी चित्रमस्थात् आयतीमग्नपुषसम् विभातीम् वाममे क्षिद्रवीनम् भिक्षमाणः ऋतस्य बुध्नपुषसामिषण्यम् नृडा महीरोदसी आविवेश महीमित्रस्य वरुणस्य माया चन्द्रेव भानुम् विदधे पुरुत्रा इमावूवाम् भ्रमजो मन्यमाना युवावतेन तुज्या अभूवन् वा अत्यदिन्द्रावरुणादिशो वाम् येन स्मासिनम् भरतः सखिभ्यः अजनो वाम् पुरुतमो रजीयाञ्छस्वत्तमपरासेजोहवीति सजोषाविन्द्रावरुणा वरद्भिर्दिवा पृथिव्यारेणुतम् हवम् मे अस्मे तदिन्द्रावरुणावशिष्यादस्मे रजिर्मारुतः सर्ववीरः अस्मान्वरोत्रीश्वरणीरवन्त्वस्मान् होत्रा भारती दक्षिणाभिः बृहस्पते जुगस्तनो हव्यानि विश्वदेव्या स्वरत्राणि दासुषे शुचिमर्कैर्बृहस्पतिमध्वरेषु नमस्यत अनाम्योजाचके ऋषभञ्चर्षणीनाम् विश्वरूपपदाभ्यम् बृहस्पतिम् वरेण्यम् इयम् ते पूषन्नाघृणे सुष्ठुतिर्देवनव्यासि अस्माभिस्तुभ्यम् सस्यते ताञ्जूढस्व गिरम् मम वाजयन्ती ममाधियम् वधूजुरीपजोषणाम् यो विश्वाभिविपश्यति भुवनासम् च पश्यति स नः पूषापिता भूपत् देवस्य सवितुर्भजम् वाजयन्तः पुरम् झा भगस्य रातिमीमहे देवम् नरस्य वितारम् विप्रायज्ञैः स्ववृत्तिभिः नमस्यन्ति धियेषिताः सोमो जिगादिगादिभिद्देवानामेतिनिष्कृतम् ऋतस्य योनिमासदम् सोमो अस्मभ्यम् द्विपदे चतुष्पदे च पशवेः अनमीवाजिषस्करत् अस्माकमायुर्वर्धयन्नभिमादीः सह मानः सोमः सधस्थमासदत् आनो मित्रावरुणा घृतैर्गव्योतिमुक्षतम् मध्वारजांसि सुक्रतु पुरुषंसा नमो वृथा मह्ना रक्षस्य राजसः ग्राघिष्टाभिः सुचिव्रता गृणानाजपदग्निनाजो नामृतस्य सीदतम् पातम् सोमामृता वृथा विश्वेश्वराय नमः यज्ञे सदमित्समञ्जवो देवासो देवमर्हिन्ये ऋरजुति क्रत्वाहन्ये ऋणे
अमर्त्यम् जगदमर्त्येष्वा देवमादेवम् जनतः प्रचेदसम् विश्वमादेवम् जनतः प्रचेदसम् सभ्रातरम् वरुणमग्नावृत्स्वदेवागच्छासुमती यज्ञवानसम् ज्येष्ठम् यज्ञवानसम् धृतावानमादित्यम् चर्षणीधृतम् राजानम् चर्षणीधृतम् सखे सखायमभ्यावृत्स्वासृङ्गचक्रम् रक्षे वरम् ह्यास्मभ्यम् दस्वरम् ह्या अग्ने वृलीकम् वरुणे सचाविदो मरुत्सु विश्वभानुषु लोकाय तुते सुसुचा न सङ्गृध्यस्मभ्यम् दस्म सङ्गृधि वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेलो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्वो सुजानो विश्वाद्वेषांसि प्रमुद्ध्यस्मत् सत्पन्नो अग्ने वमो भवोतीनेगिष्ठो अस्यावुषसोऽव्योष्टौ अवयक्ष्मनो वरुणम् वराणो वीहिवृलीकम् सुभवो नयेधि अस्य श्रेष्ठाः सुभगस्य चन्द्रग्देवस्य चित्रतमामर्त्येषु श्रीघृतम् न सप्तमज्ञाया स्वार्गादेवस्य मम्घनेव धेनोः त्रिगस्य तपरमासन्ति सत्या स्वार्गादेवस्य जनीमान्यग्नेः अनन्ते अन्तः परिवेदागाच्छुतिः शुक्रो अर्योरोरुचानः सदूतो विश्वेदभिवष्टि सद्बाहो दाहिरण्यरसोरम् सुजिह्वः रोहितस्वपुष्यो विभावा सदा रण्वष्टितुमदेव संसत् सचेतयन्मनुषो यज्ञबन्धः प्रथम् ह्यारसनजारयन्ति सक्षेत्यस्य दुर्यासु साधन् देवो मर्तस्य सधनित्वमाप सदूनो अग्निर्न यदु प्रजानन्नच्छारत्नम् देवभक्तम् यदस्य धिया यद्विश्वे अमृता अगृह्णाञ्जौष्पिता जनिता सत्यमुक्षन् यदः प्रथमः पश्चासु महो बुद्धे रजसो अस्य योनौ अपादशीर्षगुहमानो अन्तायो युवानो वृषभस्य नीरे प्रसद्ध आर्तप्रथमम् विपन्याम् मृगस्य योना वृषभस्य नीरे स्वार्हो युवापपुष्यो विभावा सप्त प्रियासो जनयन्त वृष्णे अस्माकमत्र पितरो मनुष्या अभिप्रसेदुर्मृतमासुषाणाः अस्मव्रजाः सुदुघा भव्रे अन्तर्दुस्राजन्नुषसो हुबानाः हेमर्मृजगदवांसो अद्रिन्तदेषामन्ये अभितो विवोचन् पश्वयन्द्रासो अभिकारमर्चन् विदन्तज्योतिश्च कृपन्तधीभिः एकौ यदा मनसा दृढमुग्धम् गाये मानम् परिषन्तमद्रिम् दृढन्नरोपच सादैर्येण प्रजङ्गो मन्दमुसिजो विवौरुः